सम्मधुमतेर्मधुमतेः सग्गो सम्मधुमतेर्मधुमतेभिर्मधुमतेभिर्मधुमतेः सग्गो सम्मधुमतेर्मधुमतेभिः मधुमतेर्मधुमतेभिर्मधुमतेभिः पृच्छन्ताम् मधुमतेर्मधुमतेभिः पृच्छन्ताम् मधुमतेरिति मधुमतेः मधुमतेभिः पृच्छन्ताम् मधुमतेभिः पृच्छन्ताम् महिमहि पृच्छन्ताम् मधुमतेभिः पृच्छन्ताम् मधुमतेभिरिति मधुमतेभिः पृच्छन्ताम् महिमहि पृच्छन्ताम् महि क्षत्रम् महि पृच्छन्ताम् महि क्षत्रम् महिमहि क्षत्रम् क्षत्रियाय क्षत्रम् महिमहि क्षत्रम् क्षत्रियाय क्षत्रम् क्षत्रियाय वन्मानाः क्षत्रियाय क्षत्रम् क्षत्रियाय वन्मानाः क्षत्रियाय वन्मानाः क्षत्रियाय वन्मानाः अनाधृष्टा वन्मानाः क्षत्रियाय वन्मानाः अनाधृष्टाः वन्मानाः अनाधृष्टा वन्मानाः अनाधृष्टा सीदतानाधृष्टा वन्मानाः अनाधृष्टा सीदता अनाधृष्टा सीदतानाधृष्टा अनाधृष्टा सीदत सह सीदतानाधृष्टा अनाधृष्टा सीदत सह सहौजसा सह सीदत सहौजसा सहौजसा महिमयोजसा सह सहौजसा महि ओजसा महिमयोजसौजसा महि क्षत्रम् मयोजसौजसा महि क्षत्रम् महिमहि क्षत्रम् क्षत्रियाय क्षत्रम् महिमहि क्षत्रम् क्षत्रियाय क्षत्रम् क्षत्रियाय क्षत्रम् क्षत्रियाय दधति क्षत्रियाय क्षत्रम् क्षत्रियाय दधतीः क्षत्रियाय दधति क्षत्रियाय दधतीः दधतीरिति दधतीः हरिः ओम्।